नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावको न चैनं क्लेदयन्त्यापो न शोषयति मारुत अच्छेद्योयमदायो ये महाक्लेद्यो शोष्येव च नित्य सर्वगतस्थानो रचलोऽयं सनातन अव्यक्तोऽयमचिन्त्यो यो न विकारोऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वामान्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवत् वदति तथैव चान्या आश्चर्यवच्चैनमन्य शृणोति श्रोत्वाप्येन वेदन चैव कश्चित् देहि नित्यमवद्यूयं देहि सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावीक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धास्येजोऽन्य क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिया पार्थ दभन्ते युद्धमीदृशम् अथ चे त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिञ्च हित्वा पापमवाप्स्यसि अकीर्तिञ्चाभिभूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते भयाद्रणादुपरतं मांस्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादाश्च बहून् वदिष्यन्ति तवाहिता
वृन्दन्तस्तवस्तावर्षम् ततो दुःखतरङ्गिम् ततो वा प्राप्स्यसि स्वर्गम् जीत्वा वा भोक्ष्यसि महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुखदुःखे समीकृत्वा लाभालाभौ जया जयौ ततो युद्धाय योग्यस्व नैवं पापमवाप्स्यसि एषा तेभिता साङ्ख्ये बुद्धिर्योगेऽपि मां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमाप्यस्य धर्मस्य त्राजते महतो भयात् व्यवसायात्मिका बुद्धि प्रीतिः कुरु नन्दन बहुशाखाह्यनन्तास्त बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रभुदान्त्यविवस्थित वेदवादरता पार्थ नान्यदस्थितिवादिनां कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयावधितचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुनो निर्बन्धो नित्यसत्त्वस्थो निर्योगक्षेम आत्मना यावानार्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानत कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्मा ते सङ्गोस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समात्मं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्वेक्ष कृपणाः फलहेतवः